अथ षड्विंशः सर्गः। अभिवाद्य तु कौसल्यां रामः सम्प्रस्थितो वनम् कृतस्वस्त्ययनो मात्रा धर्मिष्ठे वर्त्मनि स्थितः। विराजयन् राजसुतो राजमार्गं नरैर्वृतम् हृदयान्याममन्थेव जनस्य गुणवत्तया। वैदेही चापि तत्सर्वं न शुश्राव तपस्विनी। तदेव हृदि तस्याश्च यौवराज्याभिषेचनम् देवकार्यं स्म सा कृत्वा कृतज्ञा हृष्टचेतना। अभिज्ञा राजधर्माणां राजपुत्री प्रतीक्षति। प्रविवेशाथ रामस्तु स्ववेश्मसु विभूषितम् प्रहृष्टजनसम्पूर्णम् ह्रिया किञ्चिदवाङ्मुखः। अथ सीता समुत्पत्य वेपमाना च तम् पतिम् अपश्यच्छोकसन्तप्तम् चिन्ताव्याकुलितेन्द्रियम्। ताम् दृष्ट्वा स हि धर्मात्मा न शशाकमनोगतम् तं शोकं राघवः सोढुं ततो विवृततां गतः। विवर्णवदनं दृष्ट्वा तं प्रस्विन्नममर्षणम् आह दुःखाभिसन्तप्ता किमिदानीमिदं प्रभो। अद्य बार्हस्पतः श्रीमान् युक्तः पुष्येण राघव प्रोच्यते ब्राह्मणैः प्राज्ञैः केन त्वमसि दुर्मनाः। नाते शतशलाकेन जलफेन निभेन च आवृतं वदनं वल्गुच्छत्रेणाभिविराजते। व्यजनाभ्यां च मुख्याभ्यां शतपत्रनिभेक्षणं चन्द्रहंसप्रकाशाभ्यां वीज्यते न तवाननं। वाग्मिनो वन्दिनश्चापि प्रहृष्टास्त्वां नरर्षभ स्तुवन्तो नाद्य दृश्यन्ते मङ्गलैः सूतमागधाः। न ते क्षौद्रं च दधि च ब्राह्मणा वेदपारगाः। मूर्ध्नि मूर्धाभिषिक्तस्य ददति स्म विधानतः। न त्वां प्रकृतयः सर्वा श्रेणी मुख्याश्च भूषिताः। अनुव्रजितुमिच्छन्ति पौरजानपदास्तथा चतुर्भिर्वेगसम्पन्नैर्हयैः काञ्चनभूषणैः। मुख्यः पुष्परथो युक्तः किं न गच्छति ते ग्रतः। न हस्ति चाग्रतः श्रीमान् सर्वलक्षणपूजितः। प्रयाणे लक्ष्यते वीरकृष्णमेघगिरिप्रभः। न च काञ्चन चित्रं ते पश्यामि प्रियदर्शन। भद्रासनं पुरस्कृत्य यान्तं वीरपुरःसरम् अभिषेको यदा सज्जः किमिदानीमिदं तव। अपूर्वो मुखवर्णश्च न प्रहर्षश्च लक्ष्यते। इतीव विलपन्तीं तां प्रोवाच रघुनन्दनः। सीते तत्र भवांस्तातः प्रव्राजयति मां वनम्। कुले महति सम्भूते धर्मज्ञे धर्मचारिणि। शृणु जानकि येनेदं क्रमेणाद्यागतं मम। राज्ञा सत्यप्रतिज्ञेन पित्रा दशरथेन वै कैकेय्यै मम मात्रे तु पुरा दत्तौ महावरौ। तयाद्य मम सज्जेऽस्मिन्नभिषेके नृपोद्यते। प्रचोदितः स समयो धर्मेण प्रतिनिर्जितः। चतुर्दश हि वर्षाणि वस्तव्यं दण्डके मया। पित्रा मे भरतश्चापि यौवराज्ये नियोजितः। सोऽहं त्वामागतो द्रष्टुं प्रस्थितो विजनं वनम्। भरतस्य समीपे तेनाहं कथ्यः कदाचन। ऋद्धि युक्ता हि पुरुषा न सहन्ते परस्तवम्। तस्मान्न ते गुणाः कथ्या भरतस्याग्रतो मम। अहं तेनानुवक्तव्यो विशेषेण कदाचन। अनुकूलतया शक्यं समीपे तस्य वर्तितुम्। तस्मै दत्तं नृपतिना यौवराज्यं सनातनम्। सप्रसाद्यस्त्वया सीते नृपतिश्च विशेषतः।
अहं चापि प्रतिज्ञां तां गुरोः समनुपालयन् वनमद्यैव यास्यामि स्थिरीभव मनस्विनि या ते च मयि कल्याणि वनं मुनिनिषेवितं व्रतोपवासपरया भवितव्यं त्वया नघे कल्यमुत्थाय देवानां कृत्वा पूजां यथाविधि वन्दितव्यो दशरथः पिता मम जनेश्वरः माता च मम कौसल्या वृद्धा सन्तापकर्षिता धर्ममेवाग्रतः कृत्वा त्वत्तः सम्मानमर्हति वन्दितव्याश्च ते नित्यं याश्येषा मम मातरः स्नेहप्रणयसम्भोगैः समाहि मम मातरः भ्रातृपुत्रसमौ चापि द्रष्टव्यौ च विशेषतः त्वया भरतशत्रुघ्नौ प्राणैः प्रियतरौ मम विप्रियं च न कर्तव्यं भरतस्य कदाचन स हि राजा च वैदेहि देशस्य च कुलस्य च आराधिता हि शीलेन प्रयत्नैश्चोपसेविताः राजानः सम्प्रसीदन्ति प्रकुप्यन्ति विपर्यये औरस्यानपि पुत्रान् हि त्यजन्त्यहितकारिणः समर्थान् सम्प्रगृह्णन्ति जनानपि नराधिपाः सा त्वं वसेह कल्याणि राज्ञः समनुवर्तिनी भरतस्य रता धर्मे सत्यव्रतपरायणा अहं गमिष्यामि महावनं प्रिये त्वया हि वस्तव्यमिहैव भामिनि यथा व्यलीकं कुरुषेण कस्यचित् तथा त्वया कार्यमिदं वचो मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे षड्विंशः सर्गः अथ सप्तविंशः सर्गः एवमुक्ता तु वैदेही प्रियार्हा प्रियवादिनी प्रणयादेव संक्रुद्धा भर्तारमिदमब्रवीत् किमिदं भाषसे रामवाक्यं लघुतया ध्रुवं त्वया यदपहास्यं मे श्रुत्वा नरवरोत्तमम् वीराणां राजपुत्राणां शस्त्रास्त्रविदुषां नृप अनर्हमयशस्यं च न श्रोतव्यं त्वयेरितम् आर्यपुत्र पिता माता भ्राता पुत्रस्तथा स्नुषा स्वानि पुण्यानि भुञ्जाना स्वं स्वं भाग्यमुपासते भर्तुर्भाग्यं तु नार्येका प्राप्नोति पुरुषर्षभ अतश्चैवाहमादिष्टा वने वस्तव्यमित्यपि न पिता नात्मजो वात्मा न माता न सखी जनः इह प्रेत्य च नारीणां पतिरेको गतिः सदा यदि त्वं प्रस्थितो दुर्गं वनमद्यैव राघव अग्रतस्ते गमिष्यामि मृद्गन्ति कुशकण्टकान् ईर्ष्यां रोषं बहिष्कृत्य भुक्तशेषमिवोदकं नय मां वीरविश्रब्धः पापं मयि न विद्यते प्रासादाग्रे विमानैर्वा वैहायसगतेन वा सर्वावस्थागता भर्तुः पादच्छाया विशिष्यते अनुशिष्टास्मि मात्रा च पित्रा च विविधाश्रयं नास्मि सम्प्रति वक्तव्या वर्तितव्यं यथा मया अहं दुर्गं गमिष्यामि वनं पुरुषवर्जितं नानामृगगणाकीर्णं शार्दूलगणसेवितं सुखं वने निवत्स्यामि यथैव भवने पितुः अचिन्तयन्ती त्रील्लोकांश्चिन्तयन्ती पतिव्रतं शुश्रूषमाणा ते नित्यं नियता ब्रह्मचारिणी सहरंस्ये त्वया वीरवनेषु मधुगन्धिषु त्वं हि कर्तुं वने शक्तो रामसम्परिपालनम् अन्यस्यापि जनस्येह किं पुनर्मम मानद साहं त्वया गमिष्यामि वनमद्य न संशयः
नाहं शक्या महाभाग निवर्तयितुमुद्यतां फलमूलाशना नित्यं भविष्यामि न संशयः नते दुःखं करिष्यामि निवसन्ति त्वया सदा अग्रतस्ते गमिष्यामि भोक्ष्ये भुक्तवति त्वयि इच्छामि परतः शैलान् पल्वलानि सरांसि च द्रष्टुं सर्वत्र निर्भीता त्वया नाथेन धीमता हंसकारण्डवाकीर्णाः पद्मिनी साधु पुष्पिताः इच्छेयं सुखिनी द्रष्टुं त्वया वीरेण संगता अभिषेकं करिष्यामि तासु नित्यमनुव्रता सह त्वया विशालाक्षरं स्ये परमनन्दिनी एवं वर्षसहस्राणि शतं वापि त्वया सह व्यतिक्रमं न वेत्स्यामि स्वर्गोऽपि हि न मे मतः स्वर्गेऽपि च विना वासो भविता यदि राघव त्वया विना नरव्याघ्रनाहं तदपि रोचये अहं गमिष्यामि वनं सुदुर्गमं मृगायुतं वानरवारणैश्च वने निवत्स्यामि यथा पितुर्गृहे तवैव पादावुपगृह्य सम्मता अनन्यभावामनुरक्तचेतसं त्वया वियुक्तां मरणाय निश्चितां नयस्व मां साधु कुरुष्व याचनां नातो मया ते गुरुता भविष्यति तथा ब्रुवाणामपि धर्मवत्सलां न च स्म सीतां ब्रुवरो निनीषति उवाच चैनां बहुसन्निवर्तने वने निवासस्य च दुःखितां प्रति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे सप्तविंशः सर्गः अथ अष्टाविंशः सर्गः स एवं ब्रुवतीं सीतां धर्मज्ञां धर्मवत्सलहं न नेतुं कुरुते बुद्धिं वने दुःखानि चिन्तयन् सान्त्वयित्वा ततस्तां तु बाष्पदूषितलोचनां निवर्तनार्थे धर्मात्मा वाक्यमेतदुवाचहं सीते महाकुलीनासि धर्मे च निरता सदा इहाचरस्वधर्मं त्वं यथा मे मनसः सुखं सीते यथा त्वां वक्ष्यामि तथा कार्यं त्वया बले वने दोषा हि बहवो वसतस्तान्निबोध मे सीते विमुच्यतामेषा वनवासकृता मतिः बहुदोषं हि कान्तारं वनमित्यभिधीयते हितबुद्ध्या खलु वचो मयैतदभिधीयते सदा सुखं न जानामि दुःखमेव सदा वनं गिरिनिर्झरसम्भूता गिरिनिर्दरिवासिनां सिंहानां निनदा दुःखा श्रोतुं दुःखमतो वनं क्रीडमानाश्च विस्रब्धा मत्ता शून्ये तथा मृगाः दृष्ट्वा समभिवर्तन्ते सीते दुःखमतो वनं सग्राहाः सरितश्चैव पङ्कवत्यस्तु दुस्तराः मत्तैरपि गजैर्नित्यमतो दुःखतरं वनं लताकण्टकसङ्कीर्णाः कृकवाकूपनादिताः निरपाश्च सुदुःखाश्च मार्गा दुःखमतो वनं सुप्यते पर्णशय्यासु स्वयं भग्नासु भूतले रात्रिषु श्रमखिन्नेन तस्माद्दुःखमतो वनम् अहोरात्रं च सन्तोषः कर्तव्यो नियतात्मना फलैर्वृक्षावपतितैः सीते दुःखमतो वनम् उपवासश्च कर्तव्यो यथा प्राणेन मैथिली जटाभारश्च कर्तव्यो वल्कलाम्बरधारणम् देवतानां पितॄणां च कर्तव्यं विधिपूर्वकं प्राप्तानाम् अतिथीनां च नित्यशः प्रतिपूजनं कार्यस्त्रिरभिषेकश्च काले काले च नित्यशः
चरताम् नियमेनैव तस्माद् दुःखतरं वनम् उपहारश्च कर्तव्यः कुसुमैः स्वयमाहृतैः आर्षेण विधिना वेद्यां सीते दुःखमतो वनम् यथा लब्धेन कर्तव्यः सन्तोषस्तेन मैथिलीम् यताहारैर्वनचरैः सीते दुःखमतो वनम् अतीव वातस्तिमिरं बुभुक्षा चाति नित्यशः भयानि च महान्त्यत्र ततो दुःखतरं वनम् सरीसृपाश्च बहवो बहुरूपाश्च भामिनी चरन्ति पथिते दर्पात् ततो दुःखतरं वनम् नदी निलयनाः सर्पा नदी कुटिलगामिनः तिष्ठन्त्यावृत्य पन्थानमतो दुःखतरं वनम् पतङ्गा वृश्चिकाः कीटादंशाश्च मशकैः सह बाधन्ते नित्यमबले सर्वं दुःखमतो वनम् द्रुमाः कण्टकिनश्चैव कुशाः काशाश्च भामिनी वने व्याकुलशाखाग्रास्तेन दुःखमतो वनम् कायक्लेशाश्च बहवो भयानि विविधानि च अरण्यवासे वसतो दुःखमेव सदा वनम् क्रोधलोभौ विमोक्तव्यौ कर्तव्या तपसे मतिः न भेतव्यं च भेतव्ये दुःखं नित्यमतो वनम् तदलं ते वनं गत्वा क्षेमं नहि वनं तव विमृशन्निव पश्यामि बहुदोषकरं वनम् वनं तु नेतुं न कृतामतिर्यदा बभूव रामेण तदा महात्मनां न तस्य सीतावचनं चकारतं ततो ब्रवीद्राममिदं सुदुःखिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे अष्टाविंशः सर्गः अथ एकोनत्रिंशः सर्गः एतत्तु वचनं श्रुत्वा सीतारामस्य दुःखिता प्रसक्ताश्रुमुखी मन्दमिदं वचनमब्रवीत् ये त्वया कीर्तिता दोषा वने वस्तव्यतां प्रति गुणानित्येव तान् विद्धि तव स्नेह पुरस्कृतां मृगाः सिंहा गजाश्चैव शार्दूलाः शरभास्तथा चमराश्रुमराश्चैव ये चान्ये वनचारिणः अदृष्टपूर्वरूपत्वात् सर्वे ते तव राघव रूपं दृष्ट्वापसर्पेयुस्तव सर्वे हि बिभ्यति त्वया च सह गन्तव्यं मया गुरुजनाज्ञया त्वद्वियोगेन मे राम त्यक्तव्यमिह जीवितं न हि मां त्वत्समीपस्थामपि शक्रोऽपि राघव सुराणामीश्वरशक्तः प्रदर्शयितुमोजसा पतिः न तु या नारी न सा शक्ष्यति जीवितुं काममेवं विधं राम त्वया मम निदर्शितम् अथापि च महाप्राज्ञब्राह्मणानां मया श्रुतं पुरा पितृगृहे सत्यं वक्तव्यं किल मे वने लक्षणिभ्यो द्विजातिभ्यः श्रुत्वाहं वचनं गृहे वनवासकृतोत्साह नित्यमेव महाबल आदेशो वनवासस्य प्राप्तव्यः समया किल सा त्वया सह भर्त्राहं यास्यामि प्रियनान्यथा कृतादेशा भविष्यामि गमिष्यामि त्वया सह कालश्चायं समुत्पन्नः सत्यवान् भवतु द्विजः वनवासे हि जानामि दुःखानि बहुधा किल प्राप्यन्ते नियतं वीरपुरुषैरकृतात्मभिः कन्यया च पितुर्गेः वनवासश्रुतो मया भिक्षिण्या शमवृत्ताया मम मातुरिहाग्रतः प्रसादितश्च वै पूर्वं त्वं मे बहुतिथं प्रभो गमनं वनवासस्य कांक्षितं हि सह त्वया
कृतक्षणाहं भद्रं ते गमनं प्रति राघव वनवासस्य शूरस्य मम चर्या हि रोचते शुद्धात्मन् प्रेम भावाद्धि भविष्यामि विकल्मषाम् भर्तारमनुगच्छन्ति भर्ता हि परदैवतम् प्रेत्य भावे हि कल्याण संगमो मे सदा त्वया श्रुतिर्हि श्रूयते पुण्या ब्राह्मणानां यशस्विनां इह लोके च पितृभिर्या स्त्रियस्य महाबल अद्भिर्दत्ता स्वधर्मेण प्रेत्य भावेऽपि तस्य सा एवमस्मात् स्वकां नारीं सुवृत्तां हि पतिव्रतां नाभिरोचयसे नेतुं त्वं मां केनेह हेतुनां भक्तां पतिव्रतां दीनां मां समां सुखदुःखयोः नेतुमर्हसि काकुत्स्थ समान सुखदुःखिनी यदि मां दुःखितामेवं वने नेतुं न चेच्छसि विषमग्निं जलं वाहमास्थास्ये मृत्युकारणात् एवं बहुविधं तं सायाचते गमनं प्रति नानुमेने महाबाहुस्तां नेतुं विजनं वनम् एवमुक्ता तु सा चिन्ता मैथिली समुपागता स्नापयन्तीव गामुष्णैरश्नुभिर्नयनच्युतैः चिन्तयन्तीं तदा तां तु निवर्तयितुमात्मवान् क्रोधाविष्टां तु वैदेहीं काकुत्स्थो बह्वसान्त्वयत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे एकोनत्रिंशः सर्गाः अथ त्रिंशः सर्गाः सान्त्व्यमाना तु रामेण मैथिली जनकात्मजां वनवासनिमित्तार्थं भर्तारमिदमब्रवीत् सातमुत्तम संविघ्ना सीता विपुलवक्षसं प्रणयाच्चाभिमानाच्च परिचिक्षे पराघवं किं त्वामन्यत वैदेहः पिता मे मिथिलाधिपः रामजामातरं प्राप्य स्त्रियं पुरुषविग्रहम् अनृतं बत लोकोऽयमज्ञानाद्यदि वक्ष्यति तेजो नास्ति परं रामे तपतीव दिवाकरे किं हि कृत्वा विषण्णस्त्वं कुतो वा भयमस्ति ते यत्परित्यक्तु कामस्त्वं मामनन्यपरायणाम् द्युमत्सेन सुतं वीरं सत्यवन्तमनुव्रतां सावित्रीमिव मां विद्धि त्वमात्मवशवर्तिनीं नत्वहं मनसा त्वन्यं द्रष्टास्मि त्वदृते नघम् त्वया राघव गच्छेयं यथान्याकुलपांसनी स्वयं तु भार्यां कौमारीं चिरमध्युषितां सतीं शैलूषैव मां राम परेभ्यो दातुमिच्छसि यस्य पथ्यं च रामार्थ यस्य चार्थे वरुध्यसे त्वं तस्य भववश्यश्च विधेयश्च तवानघम् समामनादाय वनं न त्वं प्रस्थितुमर्हसि तपो वा यदि वारण्यं स्वर्गो वा स्यात् त्वया सह न च मे भविता तत्र कश्चित् पथि परिश्रमः पृष्ठतस्तव गच्छन्त्या विहारशयनेष्विव कुशकाशशरेषीका ये च कण्टकिनो द्रुमाः तूलाजिन समस्पर्शा मार्गे मम सह त्वया महावातसमुद्भूतं यन्मामवकरिष्यति रजो रमण तन्मन्ये परार्घ्यमिव चन्दनं शाद्वलेषु सदा शिष्ये वनान्तर्वनगोचरां कुथास्तरणयुक्तेषु किं स्यात् सुखतरं ततः पत्रं मूलं फलं यत्तु अल्पं वा यदि वा बहु दास्यसे स्वयमाहृत्य तन्मे मृतरसोपमं न मातुर्न पितुस्तत्र स्मरिष्यामि न वेश्मनः आर्तवान्युपभुञ्जाना पुष्पाणि च फलानि च
न च तत्र ततः किञ्चित् द्रष्टुमर्हसि विप्रियम् मत्कृते न च ते शोको न भविष्यामि दुर्भरा यस्त्वया सह सस्वर्गो निरयो यस्त्वया विना इति जानन् परां प्रीतिं गच्छ राम मया सह अथ मामेवमव्यग्रां वनं नैव नयिष्यसे विषमद्यैव पास्यामि मा वशं द्विषतां गमम् पश्चादपि हि दुःखेन मम नैवास्ति जीवितम् उज्झितायास्त्वया नाथ तदैव मरणं वरम् इमं हि सहितुं शोकं मुहूर्तमपि नोत्सहे किं पुनर्दशवर्षाणि त्रीणि चैकं च दुःखिता इति सा शोकसन्तप्ता विलप्य करुणं बहु चुक्रोशपतिमायस्ता भृशमालिङ्ग्य सस्वरम् सा विद्धा बहुभिर्वाक्यैर्दिग्धैरिव गजाङ्गना चिरसन्नियतं बाष्पं मुमोचाग्निमिवारणिः तस्या स्फटिकसङ्काशं वारि सन्तापसम्भवम् नेत्राभ्यां परिसुस्राव पङ्कजाभ्यामिवोदकं तत्सितामलचन्द्राभं मुखमायतलोचनम् पर्यशुष्यत बाष्पेण जलोद्धृतमिवाम्बुजम् तां परिष्वज्य बाहुभ्यां विसंज्ञामिव दुःखिताम् उवाच वचनं रामः परिविश्वासयंस्तदा न देवि बत दुःखेन स्वर्गमप्यभिरोचये न हि मेऽस्ति भयं किञ्चित् स्वयं भोरिव सर्वतः तव सर्वमभिप्रायमविज्ञाय शुभानने वासं न रोचयेरण्ये शक्तिमानपि रक्षणे यत्सृष्टासि मया सार्धं वनवासाय मैथिली न विहातुं मया शक्या प्रीतिरात्मवता यथा धर्मस्तु गजनासोरु सद्भिराचरितः पुरा तं चाहमनुवर्तिष्ये यथा सूर्यं सुवर्चला न खल्वहं न गच्छेयं वनं जनकनन्दिनी वचनं तन्नयति मां पितुः सत्योपबृंहितम् एष धर्मश्च सुश्रोणि पितुर्मातुश्च वश्यताम् आज्ञां चाहं व्यतिक्रम्य नाहं जीवितुमुत्सहे अस्वाधीनं कथं दैवं प्रकारैरभिराध्यते स्वाधीनं समतिक्रम्य मातरं पितरं गुरुं यत्र त्रयं त्रयो लोकाः पवित्रं तत्समं भुवि नान्यदस्ति शुभापाङ्गे तेनेदमभिराध्यते न सत्यं दानमानं वा यज्ञो वाप्याप्तदक्षिणः तथा बलकरासीते यथा सेवा पितुर्मता स्वर्गो धनं वा धान्यं वा विद्या पुत्राः सुखानि च गुरुवृत्त्यनुरोधेन न किञ्चिदपि दुर्लभम् देवगन्धर्वगोलोकान् ब्रह्मलोकांस्तथा परान् प्राप्नुवन्ति महात्मानो माता पितृपरायणाः समापिता यथा शास्ति सत्यधर्मपथे स्थितः तथा वर्तितुमिच्छामि स हि धर्मः सनातनः मम सन्नामतिः सीते नेतुं त्वां दण्डकावनं वसिष्यामीति सा त्वं मामनुयातुं सुनिश्चिता सा हि दिष्टानवद्याङ्गिवनाय मदिरेक्षणे अनुगच्छस्व मां भीरु सह धर्मचरी भव सर्वथा सदृशं सीते मम स्वस्य कुलस्य च व्यवसायमनुक्रान्ता कान्ते त्वमतिशोभनम् आरभस्व शुभश्रोणि वनवासक्षमाः क्रियाः नेदानीं त्वदृते सीते स्वर्गोऽपि मम रोचते ब्राह्मणेभ्यश्च रत्नानि भिक्षुकेभ्यश्च भोजनम् देहि चाशंसमानेभ्यः सन्त्वरस्व च माचिरम् भूषणानि महार्हाणि वरवस्त्राणि यानि च रमणीयाश्च या केचित् क्रीडार्थाश्चाप्युपस्कराः शयनीयानि यानानि मम चान्यानि यानि च देहि स्वभृत्यवर्गस्य ब्राह्मणानामनन्तरम्
अनुकूलं तु सा भर्तुर्ज्ञात्वा गमनमात्मनः क्षिप्रं प्रमुदिता देवी दातुमेव प्रचक्रमे ततः प्रहृष्टा परिपूर्णमानसा यशस्विनी भर्तुरवेक्ष्य भाषितं धनानि रत्नानि च दातुमङ्गना प्रचक्रमे धर्मभृतां मनस्विनी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे त्रिंशत् सर्गः।